पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। कारकमिति विषयः। कारकमित्यस्मिन् विषये वयं गतसप्ताहे वयम् आरम्भं कृतवन्तः। विषयम् अनुवर्तते। तत्र अयं वर्गः किञ्चित् व्याख्यानात्मकः वर्गः भवति। कारणं तत्र विषयः तादृशः अस्ति इति कृत्वा आरम्भभागेषु अनन्तरभागेषु वयं पुनः इंटराक्टिव् सेशन्स् भवति। आरम्भदिनेषु किञ्चित् अद्यापि किञ्चित् एकपक्षीयम् आक्रमणं भवति मम पक्षतः। भवताम् आक्रमणस्य अवसरः नास्ति। अत्र किञ्चित् न्यूनमेव अस्ति चेदपि तस्मात् तेन वयम् अग्रे गच्छामः। गतसप्ताहस्य विषयस्य किञ्चित् तत्र एकक्षणम् किञ्चित् गतसप्ताहस्य विषयस्य किञ्चित् अनुवर्तनं कृत्वा वयम् अग्रे गच्छामः। तत्र अहं किञ्चित् स्क्रीन् शेर् करिष्यामि। किञ्चित् द्रष्टुं शक्नोति इति मन्ये। मम स्क्रीन् द्रष्टुं शक्नोति खलु? आं महोदय। आं महोदय, आं महोदय। तर्हि एतद् गतसप्ताहस्य विषयः। यः कोऽपि वा भवतु गतसप्ताहे यदि नासीत् अनन्तरम् अद्य प्रथमवारम् आयाति तर्हि तेषां कृते किञ्चित् डिस्प्ले करोमि। इतोपि पूर्वमस्ति, परन्तु तावदहं न गच्छामि। किं नाम कारकम् इति वयं गतसप्ताहे चर्चां कृतवन्तः। कारकं नाम किं? कारकशब्दस्य व्युत्पत्तिं तु अहं गतसप्ताहे दर्शितवान्। तत्र कारकमिति कृञ्धातोः तत्र करण अर्थे तत्सर्वम् अभवत्। तत् इदानीं लुट्टु प्रत्ययः इत्यादिकं तत्र क्रियान्वयी कारकम् इति उक्तं। क्रियासम्बन्धः, क्रियायाः अन्वयः नाम क्रियान्वयः, अन्वयो नाम सम्बन्धः इत्यर्थः। अन्वयः सम्बन्धः इत्यर्थः। तर्हि क्रियया सह यस्य सम्बन्धः भवति तद् कारकम् इत्युच्यते। तत्र क्रियासम्बन्धः कीदृशः भवति तदाधारेण कारकाणां नाम्नि परिवर्तनानि भवन्ति। कर्ता, कर्म, करणम् इत्यादि इत्यादि भवन्ति इति उक्तम्। क्रियान्वयः अस्य अस्ति इति क्रियान्वयी इति भवति। क्रियान्वयी कारकम् इति उक्तं खलु। क्रियान्वयः अस्य अस्ति इति क्रियान्वयी। कारकं क्रियान्वयी भवति, अर्थात् तस्य क्रियान्वयः भवति। क्रियान्वयः अस्य अस्ति इति तद्धितरूपमस्ति क्रियान्वयी इति अस्ति। तर्हि तत्र यः क्रियया अन्वेति अथवा सम्बन्धं प्राप्नोति सः कारकम् इत्युच्यते इति फलितार्थः इति एतावत् मया विवरणं कृतं। तदर्थम् अहम् एतदपि उदाहरणम् उक्तवान्। यदा रेल्याने इञ्जिन् भवति, तेन सह अन्य कम्पार्ट्मेण्ट्स् तेन सह युज्यते। एवमेवं वाक्येपि क्रिया इति इञ्जिन् अस्ति। क्रियां विना वाक्यं न चलति। क्रियायाः अभावेन वाक्यं न चलति इति तस्मिन् विषये अस्ति काचन चर्चा। तदहम् अग्रे करिष्यामि।
यदा कुत्रचित् केवलं शब्देन नामरूपेणैव तत्र वस्तुतः अर्थबोधः भवति तस्मिन् विषये अहम् अग्रिमवर्गेषु अहं विवरणं करिष्यामि। कश्चन दीर्घकालीनः वर्गः भवति एषः। अस्तु नाम तर्हि कारकम् इति उक्तम्। एतदपि अहं ह्यः गतवर्गे मया प्रतिपादितं। तत्र भिन्न भिन्न एतत् प्रतिपादितं। तत्र पाचकः पचति इत्यत्र पाचकः इति कर्ता, गां स्पृशति इत्यत्र गौः इति स्पर्शनक्रियायाम् अन्वेति, अतः सा कारकं, तच्च प्रकृते कर्मकारकं। परशुना छिनत्ति इत्यत्र परशु करणकारकं। बालाय फलं ददाति इत्यत्र बालः दानक्रियायाम् अन्वेति, अतः बालः कारकं सम्प्रदानकारकं तदपि उक्तं। प्रासादात् पतति इति उक्तम्। अत्र प्रासादः पतनक्रियायाम् अन्वेति, अतः प्रासादः अपादानकारकं। पीठे उपविशति इति उक्तम्। अत्र पीठम् उपवेशनक्रियायाम् अन्वेति, अतः पीठं कारकं, तच्च प्रकृते अधिकरणकारकम् इति उक्तम्। एवं वयं दृष्टवन्तः कर्तृकारकं क्रियायां साक्षात् अन्वेति, अन्यानि कारकाणि तु परम्परया अन्वेति। किमर्थं परम्परया अन्वेति? कर्तृकारकं तु साक्षात् अन्वेति। तत्र परम्परया क्रियायाम् अन्वयं प्राप्नुवन्ति अन्यकारकाणि। कारणं तत्र तदग्रे इदानीम् अद्यतन चर्चाविषयः अस्ति। किमर्थं तथा भवति? कारणं कर्तारं विना तु क्रिया न भवति। कर्ता क्रियासिद्धौ अत्यन्तं प्रधानं भवति। कर्ता तस्य विना क्रिया तु न भवति, क्रिया तु न सम्भवति। तेन कारणेन कर्तृकारकं तु प्रधानमेव भवति। कर्तृकारकं क्रियायां साक्षात् अन्वेति। यदा रामः गच्छति इति अस्ति एव, गमनक्रियायाः कर्ता तु रामः एव। रामेण विना क्रियायाः व्यापारः एव न चलति तत्र। अनन्तरम् अन्य सर्वं रामः विद्यालयं गच्छति अथवा रामः गृहात् गच्छति, रामः दशवादने गच्छति, रामः पठनाय गच्छति, तत्सर्वं भिन्नं। तत्सर्वं तत्र किं भवति? तत्सर्वं परम्परया प्राप्नोति। तत्र एतत् मुख्यं। तर्हि क्रियायाम् अन्वयः इति भवति। इदानीं वयं किञ्चित् अत्र एकं विषयं पश्यामः। वयम् एतावत् गतसप्ताहे एतावत् पर्यन्तम् अहं पश्यामि दृष्टवन्तः इति मन्ये। तत्र अन्यानि कारकाणि तु परम्परया क्रियायाम् अन्वयं प्राप्नोति इति एतावत् पर्यन्तं वयं गतसप्ताहे दृष्टवन्तः। क्रियायाम् अन्वयः इति विषये तत्र इदानीं किञ्चित् वयं पश्यामः। यदा भवतां हस्ते तद् किं वदति, तत् पुस्तकमस्ति खलु, किं पुस्तकं, यदा भवतां कारकम् इति पुस्तकं, तस्य कारकम् इति पुस्तकस्य कवर् पेज् भवन्तः पश्यन्तु, तदेव अत्र मुद्रितमस्ति, अन्तः अपि अस्ति। तत्र पश्यतु, इदानीम् अत्र एका क्रिया अस्ति, अत्र एका क्रिया अस्ति। अहं किञ्चित् एतद् अत्र पश्यतु, क्रिया अस्ति। क्रिया एकम् एतदपि किञ्चित् ओपन् करोमि अहम्। अत्र उभयमपि भवति। एकं वाक्यं वयं पश्यामः। तत्र वाक्यमस्ति, एकं क्रियापदं पश्यामः। क्रियापदमस्ति ददाति इति क्रियापदमस्ति। ददाति इति एकं क्रियापदमस्ति। तत्र पश्यतु, भवन्तः तत्र द्रष्टुं शक्नुवन्ति। ददाति इति क्रियापदं, तद् मध्यभागे तत्र दत्तमस्ति, ददाति इति दत्तमस्ति। तर्हि वयम् इदानीं तस्य अन्वयं कुर्मः, एकैकस्य शब्दस्य अन्वयं कुर्मः। तत्र प्रथमः प्रश्नः ददाति इति भवति। आकाङ्क्षां कुर्मः वयं। ददाति इति आकाङ्क्षा भवति चेत् तत्र प्रथम आकाङ्क्षा भवति कः ददाति, कः ददाति, कः ददाति इति आकाङ्क्षा भवति। तर्हि कः ददाति इत्यस्य वयं पश्यामः। तत्र कः ददाति इत्यस्य तत्र उत्तरमस्ति। किम् उत्तरमस्ति? राजा ददाति, राजा ददाति इति अस्ति। राजा ददाति इति अस्ति। तर्हि तत्र प्रथमप्रश्नः अस्ति कः ददाति। तर्हि तत्र राजा ददाति इति अभवत्। इति कः इति प्रश्नस्य उत्तरम् अभवत्, कः इत्यस्य उत्तरम् अभवत्। तर्हि पुनः प्रश्नः अस्ति द्वितीयः। तर्हि कः ददाति, कः ददाति इति प्रश्नः। अनन्तरं द्वितीयः प्रश्नः अस्ति किं ददाति। द्वितीयः प्रश्नः किं ददाति इति, अथवा किं ददाति
कं ददाति किं ददाति यदा कः कं ददाति यदा लिङ्गानुसारं तस्य भेदः अहं सामान्यरूपेण नपुंसकलिङ्गस्य प्रयोगं कुर्वन् अस्मि तत्र किं ददाति इति तत्र उत्तरमस्ति गां ददाति इति उत्तरमस्ति गां ददाति तस्यापि सम्बन्धः केन सह पश्यतु गाम् इत्यस्य सम्बन्धः ददाति इति क्रियया सह सम्बन्धः राजा इत्यस्यापि सम्बन्धः केन सह क्रियापदेन सह सम्बन्धः तर्हि राजा ददाति गां ददाति इति अस्ति तर्हि कथम् अन्वयः भवति इदानीं राजा गां ददाति इति अन्वयः जातः तर्हि इतोपि एकः शब्दः इतोपि तत्र योजितः किमस्ति तत्र एवं गां ददाति इति क्षम्यताम् राजा गां ददाति इति अभवत् इदानीं कर्ता अस्ति कर्म अपि अभवत् गां ददाति किं नाम कर्म इति विषये वयम् अग्रे पश्यामः तत्र चिन्ता नास्ति तदहं तस्मिन् यदा कर्मकारकस्य विवरणं यदा करिष्यामि तदा तस्य विवरणं करिष्यामि तर्हि इदानीं कर्म इति जानातु तर्हि राजा ददाति गां ददाति इति अभवत् तदनन्तरं नेक्स्ट् किमस्ति केन ददाति कः काम् अनन्तरं केन ददाति इत्यस्य उत्तरम् अत्र अस्ति हस्तेन ददाति पश्यतु अन्वयं कथं पश्यतु हस्तेन इति शब्दस्य केन सह सम्बन्धः क्रियापदेन सह सम्बन्धः अस्ति क्रियान्वयः अस्ति अत्र एकैकस्यापि क्रियान्वयं दर्शयामि अहम् एकैकस्यापि क्रियान्वयं दर्शयामि क्रियान्वयम् अस्ति चेत् क्रियान्वयी भवति क्रियान्वयी इत्युक्ते कारकमस्ति अत्र पश्यतु राजा इत्यस्य ददाति इति क्रियया सह अन्वयः अस्ति रैट् अन्वयः अस्ति सम्बन्धः अस्ति इति कृत्वा राजा इति शब्दः क्रियान्वयी अस्ति चेत् कारकम् अस्ति चेत् किं नाम कारकम् अस्ति कर्तृकारकम् अस्ति एवं तस्य कनेक्शन् करणीयम् अत्रापि पश्यतु ददाति इति क्रिया गाम् इति शब्दस्य ददाति इति क्रियया सह सम्बन्धः अस्ति रैट् क्रियान्वयः अस्ति चेत् क्रियान्वयी अस्ति चेत् कारकम् अस्ति चेत् किं नाम कारकम् अत्र उक्तम् अस्माभिः कर्मकारकम् इति अभवत् गाम् इति अत्र कर्मकारकम् तृतीयः शब्दः हस्तेन ददाति इति शब्दस्य ददाति इति क्रियया सह अन्वयः अस्ति तस्मात् हस्तेन इति शब्दः क्रियान्वयी कारकं कीदृशं कारकं तत्र उत्तरमस्ति कारणकारकम् तद् वयं कर्ता कर्मं च करणं सम्प्रदानम् अपादानम् अधिकरणम् इति षड् कारकाणि गतसप्ताहे वयं पठितवन्तः तद् पुनः इदानीं भवन्तः जानन्ति तत् सर्वे जानन्ति तर्हि पश्यतु हस्तेन ददाति इति हस्तेन इत्यपि कारकमस्ति किं कारकमस्ति तत् करणकारकमस्ति साधकतमं करणम् इत्युच्यते करणं तत् विवरणम् अग्रे इदानीं केवलं तर्हि वयं पश्यामः राजा गां कथं केन ददाति सः एकं भृत्यं प्रेषयित्वा न ददाति स्वयं किं करोति हस्तेन ददाति तर्हि वाक्यं कथं वर्धते इति पश्यतु सर्वं कनेक्टिंग लिंक इत्युक्ते ददाति अस्ति यदा ददाति नास्ति चेत् किमपि न भवति यदा उदाहरणाय अहम् इदानीं पश्यामि अहं ददाति डिलीट करोमि पश्यतु इदानीं किमस्ति राजा गां हस्तेन वाक्यं भवति वा न वाक्यं न भवति केवलं पदसमूहः भवति पदसमूहः वाक्यं न बाल्यकाले KG1 क्लास् मध्ये वयं वदामः पदसमूहः वाक्यम् इति तत् KG1 डेफिनिशन् अस्ति पदसमूहः वाक्यं परन्तु अग्रे हाईस्कूल मध्ये तद् व्याख्यानं न चलति पश्यतु अत्र पदसमूहः अस्ति राजा अस्ति गाम् अस्ति हस्तेन अस्ति परन्तु एतद् वाक्यं नास्ति कदा एतद् वाक्यं भवति इदानीं वाक्यं भवति पश्यतु इदानीं वाक्यम् अभवत् राजा किमर्थं वाक्यं भवति एतत् भवताम् आकांक्षा शान्ता भवति
राजा गां हस्तेन। सो भवताम् आकांक्षा भवति, अर्थात् किम् अग्रे अग्रे किम् अग्रे किम् इति एका आकांक्षा जिज्ञासा भवति। सा क्रियां विना तत् न भवति, क्रियां विना न भवति। तस्मादेव भवन्तः पश्यन्तु, एतस्य भेदं पश्यतु। ददाति इति वयं कृतवन्तः, ददाति इति कृत्वा भवतः आकांक्षा जिज्ञासा शान्ता। किमर्थम्? अभवत् राजा गां हस्तेन ददाति, विषयः समाप्तः, क्लोस् इति सम्प्रदायः। तर्हि इदानीं पश्यतु, राजा गां हस्तेन ददाति, कर्तृकारकं कर्म करणं क्रिया इति अभवत्। अग्रे गच्छामः। इदानीं प्रश्नः कस्मै ददाति, कस्मै ददाति इति प्रश्नः। तस्य उत्तरमस्ति विप्राय ददाति इति उत्तरं। विप्राय ददाति, विप्राय ददाति इति। तर्हि विप्रः अत्र कः? विप्रः कारकम् अभवत्, कारणं विप्राय ददाति क्रियान्वयी अभवत्, क्रियान्वयी अभवत्, कारकम् अभवत्। कारकमस्ति चेत् कीदृशं कारकम्? अहं यदा नवीनाः जनाः भवन्ति, यदि अद्यतनवर्गे पुनरपि एकवारं वदामि, तस्य एकम् उदाहरणम् अहं गतसप्ताहे उक्तवान्। रामः इति कश्चन गृहस्थः, रामस्य पत्नी अस्ति, रामस्य पुत्रः अस्ति, रामस्य भ्राता अस्ति, रामस्य मातापितरौ स्तः। तर्हि एकैकस्य रामेण सह सम्बन्धः भिन्नः। पत्न्याः कृते रामः पतिः, अपत्यस्य कृते रामः पिता। तर्हि सः सम्बन्धः तेन शब्देन उच्यते। रामसीतयोः सम्बन्धः पतिपत्नी इति धर्मेण व्यवह्रियते। कारकम् अपि एकप्रकारस्य धर्मः अस्ति एषः, अर्थात् एक क्रियापदम् अनन्तरम् एकम् अपरं सुबन्धं पदं नामरूपं, तयोः सम्बन्धस्य व्याख्या अस्ति कारकम्। अर्थात् तत्र कीदृशसम्बन्धः? यदा एकस्य सम्बन्धः मातुलः इति भवति केन सह, एकस्य अपरेण सह सम्बन्धः भ्राता इति भवति। तर्हि एवमेवम् अत्र विप्राय इति पदस्य ददाति इति क्रियापदेन सह कीदृशः सम्बन्धः, कीदृशः अन्वयः? तत्र उक्तं सम्प्रदानम् इति। यदा अत्र मातुलः, भ्राता, पति, पत्नी इत्यादि वयं वदामः, तद्वत् अत्र वयं किं वदामः? अत्र सम्प्रदानम्, अपादानं, कर्म इति एतयोः सम्बन्धं वयं दर्शयामः। अन्वयः नाम सम्बन्धः, क्रियान्वयः नाम क्रियासम्बन्धः। कीदृशक्रियासम्बन्धः? अत्र सम्प्रदानम् इति। तर्हि विप्राय ददाति इति अभवत्। पश्यतु, इदानीं तदपि अभवत्। किं करणीयम्? इदानीं पश्यामः। विप्राय ददाति, पश्यतु, राजा गां हस्तेन विप्राय ददाति इति अभवत्। यदा तेन यदा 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 एवम् अस्माकं क्रमः गच्छति। इदानीं अग्रे पश्यामः पुनः वयम्। अग्रे किं भवति इति पश्यामः। अग्रिमः शब्दः कुतः अथवा कस्मात् इति आकांक्षा। कस्मात् इति आकांक्षा। तर्हि राजा ददाति, गां ददाति, हस्तेन ददाति, विप्राय ददाति। मिलित्वा राजा गां हस्तेन विप्राय ददाति इति अभवत्। अग्रिमः शब्दः गोष्ठात्। कस्मात् ददाति, अपादानम्, अपादानकारकं। कस्मात् ददाति, तत्र गोष्ठात् इति शब्दस्य ददाति इति क्रियापदेन सह सम्बन्धः अपादानसम्बन्धः, अपादानकारकम्, अपादानसम्बन्धः। पश्यतु, गोष्ठादित्यस्यापि शब्दस्यापि केन सह सम्बन्धः भवति? ददाति इति क्रियापदेन सह साक्षात् सम्बन्धः भवति। साक्षात् सम्बन्धः अस्ति, साक्षात् इति सम्बन्धः अस्ति। पूर्वं कर्तृदृष्ट्या पश्यामः चेत् परम्परया सम्बन्धः अस्ति। पश्यामः इदानीं। तर्हि गोष्ठात् ददाति, कस्मात् ददाति, गोष्ठात् ददाति, अथवा कुत्र ददाति, कस्मात् ददाति इति गोष्ठात् ददाति इति उत्तरम् अभवत्। तदपि वयं योजयामः। इदानीं विप्राय किं लेखनीयं? गोष्ठात् ददाति इति अस्ति खलु। एकक्षणं। गोष्ठात् इति मुद्रणं।
गोष्ठात् इति आगतं रैट् गोष्ठात् ददाति इति अभवत् इदानीं किं किं जातम् इति एकवारं पुनः पश्यामः कर्ता कर्म हस्तेन इति करणं विप्राय इति सम्प्रदानं गोष्ठात् इति अपादानम् एवं राजा गां हस्तेन विप्राय गोष्ठात् ददाति इति सम्प्रदानपर्यन्तम् अभवत् इदानीम् अन्तिमः प्रश्नः कुत्र ददाति अन्तिमः प्रश्नः कुत्र ददाति उत्तरं गंगातीरे गंगातीरे ददाति गंगातीरे ददाति अधिकरणम् अत्र सम्बन्धः अस्ति अधिकरणम् इति सम्बन्धः तर्हि गंगातीरे ददाति इति गंगातीरे इति शब्दस्य ददाति इति क्रियया सह अन्वयः गंगातीरे इति क्रियान्वयी क्रियान्वयी इति कारकं कीदृशं कारकम् अधिकरणकारकम् इति अस्ति अधिकरणकारकं गंगातीरे इति अधिकरणकारकं तर्हि तदपि वयं योजयामः गंगातीरे इति अभवत् पश्यतु इदानीम् अधिकरणकारकमपि अभवत् इदानीं पूर्णवाक्यं कथम् अभवत् राजा गां हस्तेन विप्राय गोष्ठात् गंगातीरे ददाति इति पूर्णवाक्यम् अभवत् तर्हि किं किं कारकम् आगतम् इति एकवारं पश्यन्तु भवन्तः राजा इति किं कारकं कर्तृकारकं कर्तृकारकं तदनन्तरं पुनः गां कर्मकारकं कर्मकारकं हस्तेन करणकारकं विप्राय सम्प्रदानकारकं गोष्ठाद् आपादानकारकं गंगातीरे अधिकरणकारकं ददाति इति क्रियापदम् अयोध्यायाः इति एकः शब्दः अवशिष्टः अस्ति अत्र षष्ठी विभक्ति अस्ति तस्य सीट् नास्ति अत्र उपवेष्टुं स्थानं नास्ति तत्र प्रथमगणे प्रथम आवल्यां तस्य स्थानं नास्ति राजा इति प्रथमा गाम् इति द्वितीया हस्तेन इति तृतीया विप्राय चतुर्थी गोष्ठात् पञ्चमी गंगातीरे सप्तमी इति अभवत् एषा एव समस्या अस्ति षड् कारकाणि षड् विभक्तयः अभवत् अन्ततः गत्वा षष्ठी विभक्ति वस्तुतः रिक्ता जाता तस्य कारकमेव नास्ति तत्र इति अस्ति तर्हि तत्र किं करणीयं भवति इदानीं तस्य समस्या अस्ति तदेव षष्ठी विभक्ति विषये विशेषविवरणं कर्तव्यं भवति किमर्थम् इत्युक्ते तत्र किमस्ति सम्बन्धः दर्शयति सम्बन्धः अस्ति राजा अस्ति राजा अस्ति प्रश्नः अस्ति तत्र कस्य राज्यस्य राजा अस्ति सः कस्य राजा अथवा कस्य नगरस्य राजा कस्य राज्यस्य राजा इति अस्ति तर्हि तत्र उत्तरमस्ति अयोध्यायाः राजा तत्र सम्बन्धः कथं भवति पश्यतु अत्र अयोध्यायाः इति शब्दस्य ददाति इति क्रियया सह सम्बन्धः नास्ति अयोध्यायाः इति शब्दस्य केन सह सम्बन्धः राजा इति पदेन सह सम्बन्धः राजा इति पदेन सह सम्बन्धः ददाति इत्यनेन सह सम्बन्धः नास्ति तस्मात् अयोध्यायाः इति शब्दः क्रियान्वयी न क्रियान्वयः नास्ति क्रियान्वयी नास्ति इति कृत्वा तत् कारकं नास्ति तद् साक्षात् षष्ठी विभक्ति सम्बन्धार्थे षष्ठी विभक्ति भवति तत्र विशिष्य किमपि कारकं नास्ति तस्मात् किं वदामः षष्ठी विभक्ति कारक विभक्ति नास्ति षष्ठी विभक्ति कारक विभक्ति नास्ति अन्याः विभक्तयः कारक विभक्तयः सन्ति इति भेदः तर्हि अयोध्यायाः इति वयं कुत्र योजयामः इदानीं पश्यतु अयोध्यायाः इति ददाति इत्यत्र योजयितुं वयं न शक्नुमः अस्माभिः कुत्र योजनीयं भवति अत्र योजनीयं भवति अयोध्यायाः इति अथवा अन्यत्र अपि योजयितुं शक्नुमः खलु न तत्तु अहं पोसिशन् विषये न वदामि मम
मम मम कथनं किञ्चित् भवन्तः केवलं प्रत्यक्षं तन्न चिन्तयतु। मम कथनस्य आशयः भवन्तः अत्र अत्र अयोध्यायाः स्थापयति चेदपि अन्वये तु अयोध्यायाः इति कुत्र भवति? अयोध्यायाः इति अत्रैव भवति। राजा सहितं राजा अयोध्यायाः इति अत्रैव भवति। राज्ञा सह एव तस्य सम्बन्धः असम्बन्धः भवति। भवन्तः संस्कृतभाषायां पदं कुत्र लिखति इति विषयः नास्ति वाक्ये। तेन सह अर्थेन सह कोऽपि समयः राम किल्ड रावण रावण किल्ड राम इव इद विपरीतार्थः अत्र न भवति। तत्र पोसिशन् महत्त्वपूर्णं नास्ति, कारणं वयम् अस्माकं प्रत्ययाः तेन सह युक्ताः सन्ति। तद् एक अस्माकं लिङ्ग्विस्टिक् स्पेशालिटी अस्ति भाषायाः। अस्माकं प्रकृति अनन्तरं प्रत्ययः मिलितः अस्ति। तेन कारणेन प्रकृतिप्रत्यय सम्बन्धः अस्ति इति कृत्वा भवन्तः राजा अयोध्यायाः गोष्ठात् गङ्गातीरे ददाति हस्तेन विप्राय एवं पठति चेदपि अन्ततः गत्वा अन्वयः तु एवमेवं भवति। अयोध्यायाः राजा, तर्हि अत्र एतयोः द्वयोः सम्बन्धः आगतः। पश्यतु, एतयोः द्वयोः सम्बन्धः अत्र सम्बन्धः। प्रश्नः अस्ति महोदय, एकः प्रश्नः अस्ति महोदय। इदानीं षष्टिविभक्तेः सम्बन्धः सप्तमीविभक्तेः पदस्य अपि भवति खलु? तद् भवितुम् अर्हति इति। उदाहरणम् अयोध्यायाः गङ्गातीरे ददाति इत्यपि वाक्यं भवितुम् अर्हति खलु? अयोध्यायाः गङ्गातीरे इति भिन्नः अर्थः भवति। तत्र अयोध्यायाः गङ्गातीरे ददाति इति भवान् वदति चेदपि अयोध्यानगरी अयोध्यानगर्याः गङ्गातीरे ददाति इति तत्र विभक्ति का अस्ति? यदि भवान् षष्ठी स्वीकरोति तर्हि गङ्गातीरे इत्यनेन सह एव अन्वयः भवति। यदि भवान् सप्तमी विभक्ति स्वीकरोति तर्हि अधिकरणार्थः भवति। सत्यं, कारण अयोध्यायाः तादृशमपि वयं वाक्यं रचयितुं अयोध्या शक्नुमः इति खलु? स्त्रीलिङ्गशब्दः, अयोध्या स्त्रीलिङ्गशब्दः इति कृत्वा तत्र किं भवति? तत्र अयोध्यायाम् इति भवति सप्तमी। अयोध्यायाः इति भवान् अत्र करोति तर्हि गङ्गातीरे इति करोति चेत् सम्बन्धः एव अर्थः भवति। ददाति इत्यनेन सह सम्बन्धः न भवति। अयोध्यायाः गङ्गायाः तीरम् अयोध्यायाः गङ्गातीरं तस्मिन् अयोध्यायाः गङ्गातीरे इति सम्बन्धः एव भवति तत्र। तर्हि भिन्न भिन्न अर्थेषु भिन्न भिन्न स्थले वयं भिन्न भिन्न पदेन सह सम्बन्धं कारयितुं शक्नुमः। कारणीयं भवति। यदा यदा उदाहरणं यदा पश्यतु, दशरथस्य पुत्रः रामः अस्ति। पश्यतु, अत्र पश्यतु, वाक्यं पश्यतु। अस्ति, कः अस्ति? रामः अस्ति। पुत्रः रामः अस्ति। कस्य पुत्रः रामः अस्ति? दशरथस्य पुत्रः रामः अस्ति। दशरथस्य इति शब्दस्य साक्षात् अस्ति इति पदेन सह सम्बन्धः नास्ति। दशरथस्य इति शब्दस्य सम्बन्धः पुत्रः इति शब्देन सह भवति। माधव महोदय वा कोऽपि कवि प्रश्नः पृष्टवान्। तर्हि षष्ठी विभक्त्याः तत्र साक्षात् क्रियान्वयी न भवेत् इति तत्पदं यत् पदं षष्ठी विभक्ते भवति तस्य क्रियायाः सम्बन्धः न भवति खलु? क्रियया सम्बन्धः न भवति। नास्ति इति प्राथमिकं विवरणम्। अहं तदेव वदामि। कुत्रचित् भवति, तद् भिन्नः विषयः। षष्ठी विभक्त्याः कारकत्वमपि कुत्रचित् तथा तस्मिन् अर्थे भवति। तदहम् अनन्तरं वदामि, यदा विवरणं भविष्यति अग्रे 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 तदा तस्मिन्। इदानीम् एतत् सामान्यं विवरणं, सामान्यं विषयप्रवेशः एषः। कुत्रचित् कारकत्वं भवति तदहं वदामि, यदा समयानुसारं वदामि। समयानुसारं भवति। कुत्रचित् कर्तृर्थे कर्मार्थे च षष्ठी विभक्ति भवति। कर्तृर्थे कर्मार्थे च षष्ठी विभक्ति भवति। यत्र कर्तृकर्मणोः कृति इति तत्र नियमः अस्ति। कृत् प्रत्ययानां योगे
कृत्प्रत्ययानां योगे तत्र कर्तृर्थे कर्मार्थे च षष्ठी विभक्ति भवति। तत् तस्मिन् विषये स्पेशल विवरणमस्ति, विशेषं विवरणमस्ति। तद् यदा षष्ठी विभक्ति वयं चर्चां कुर्मः तत्र अहम् एतस्मिन् विषये अधिकं विवरणं करोमि। भवतां जिज्ञासा उत्तमा अस्ति। प्राथमिकस्तरे एषः एतद् विवरणं पर्याप्तम्। अग्रे यदा यदा अस्माकं वर्गः अग्रे गच्छति तदा तदा विवरणं करिष्यामि। महोदय, मम एकः प्रश्नः अस्ति। क्रियाविशेषणस्य स्थानं कुत्र भवति महोदय? वेगेन क्रियाविशेषणविषये महोदय, क्रियाविशेषणविषये अहम् अनन्तरं वदिष्यामि। क्रियाविशेषणमिति तदेक अपरः विषयः, सः एकः अपरः विषयः। इदानीं तत्र गच्छति चेत् सर्वेषां कृते तद् अस्माकं भिन्नभिन्नप्रकारस्य भिन्नभिन्नस्तरस्य जनाः अत्र उपविष्टाः सन्ति। अहं निश्चयेन वदिष्यामि, निश्चयेन अग्रे वदिष्यामि। पॉइंट नोटेड अहं वदिष्यामि। क्षम्यताम्, अहम् एवं करिष्यामि। इदानीं मम विवरणम् अहम् अग्रे करिष्यामि। अनन्तरम् अहं 7:25 अहं मम व्याख्यानम् अत्र समापयामि। तदनन्तरं भवन्तः कृपया तदनन्तरं भवन्तः प्रश्नान् पृच्छन्ति चेत् वयं मम लिङ्क् अहम् अग्रे नेतुं शक्नोमि। यद् बहु अनिवार्यमस्ति भवन्तः मध्ये पृच्छन्तु, अन्यथा भवन्तः अन्तिमं प्रश्नान् पृच्छन्ति चेत् वयं किञ्चित् लिङ्क् अग्रे नेतुं शक्नुमः इति मम एकमतं। भवते अनुमतमस्ति चेत् चिन्ता नास्ति, अन्यथा न महोदय मया प्रष्टव्यमेव अस्ति, अन्यथा मम जिज्ञासा शान्ता न भवेत् इति कस्यापि अस्ति, ते प्रष्टुं शक्नुवन्ति। स्वागतमस्ति, चिन्ता नास्ति, अग्रे गच्छामः। तर्हि इदानीं मम विषयः अत्र क्लियर् अस्ति महोदय। किमस्ति? इदानीम् अयोध्यायाः राजा गां हस्तेन विप्राय गोष्ठात् गंगातीरे ददाति इति इदानीं वाक्यं। तत्र पुनः अयोध्यायाः इति विषयः, अयोध्यायाः इति विषयः तु षष्ठी अस्ति इति वयं दृष्टवन्तः। तर्हि अयोध्यायाः इति षष्ठी इति कृत्वा तस्य डैरेक्ट् क्रियापदेन सह सम्बन्धः नास्ति इति तत्र किमस्ति? तद् कारकविभक्ति इति नास्ति षष्ठी। तत्र तेन कारणेन विभक्तयः द्विधा भवन्ति। एकं तु कारकविभक्ति अस्ति, अनन्तरम् उपपदविभक्ति अपि भवति। तद् उपपदविभक्ति किमस्ति, कारकविभक्ति किमस्ति इति वयम् अग्रे अस्माकम् अग्रे गमनकाले वयं पठामः। तर्हि इदानीम् एतत् पर्यन्तं भवन्तः दृष्टवन्तः। इदानीं वयम् अग्रे पश्यामः। एतत् भवन्तः पश्यन्तु। इदानीम् एतदेव वाक्यं वयं तत्र पूर्वं कृतवन्तः। एकवारं केवलं पठामः। कः, कां, केन, कस्मै, कस्मात्, कुत्र ददाति अयोध्यायाः इति प्रश्नः। तस्य उत्तरमस्ति अयोध्यायाः राजा। पश्यतु, अयोध्यायाः इति कंसे दत्तमस्ति। किमर्थम् इत्युक्ते तस्य डैरेक्ट् क्रियापदेन सह सम्बन्धः नास्ति इति दर्शयितुम्। अयोध्यायाः राजा गां हस्तेन विप्राय गोष्ठात् गंगातीरे ददाति इति वाक्येन समाहितः भवति। अतः दानक्रियायां षडपि कारकाणि अन्वितानि भवन्ति इति स्पष्टम्। कस्य राजा इति प्रश्नस्तु अयोध्यायाः राजा इत्यनेन समाहितः भवति। कस्य राजा अस्ति सः, परन्तु कस्य राजा अस्ति? उत्तरम् अयोध्यायाः राजा इत्यनेन समाहितः भवति। अनन्तरं किमस्ति? अयोध्यायाः अन्वयः राज्ञी एव। अयोध्यायाः इति पदस्य अन्वयः अत्र राजा इति राज्ञी एव, न दानक्रियायाम्। अतः षष्ठी, तस्मात् शेषषष्ठी इत्युच्यते। षष्ठी कारकं न इति उद्घोषः इति नियमः। एवं तावत्पर्यन्तम् इदानीम् उक्तं विवरणम् अस्ति। एतावत् स्पष्टं जातं स्यात् इति मन्ये। यदि भवते एतत् स्पष्टम् अभवत् तर्हि वयम् अग्रे गन्तुं शक्नुमः। रैट्, अहम् अग्रे गच्छामि। इत्थं च क्रियया सह कारकाणां सम्बन्धस्य परिशीलनाय प्रश्नोत्तररूपः
पन्थाः सुगमः तदेव वयं यदा काव्यादिकं पठामः तत्र वयम् आकाङ्क्षापद्धति इति वयं वदामः कारणं प्रश्नोत्तररूपेण कारकाणां सम्बन्धं वयं स्पष्टं कर्तुं शक्नुमः यदा उदाहरणाय यथा कः पचति इति प्रश्नः कः पचति इति प्रश्नः तर्हि कः पचति इति वयं वदामः तर्हि तस्य वस्तुतः अर्थः कः कः पचति इत्यस्य कः अर्थः कः पाकक्रियां निर्वर्तयति इत्यर्थः कः पचति इत्युक्ते तस्य इतोपि विवरणं तस्य वाक्यस्य कथं भवति कः पचति इत्यत्र भागद्वयं पचति इत्यत्र पच इति धातु ति इति क्रियापदं क्षम्यतां प्रत्ययः तर्हि पच इति पाकक्रिया ति इति निर्वर्तयति इति भागः तर्हि कः पचति इत्युक्ते कः पाकक्रियां निर्वर्तयति इति उत्थितायाः आकाङ्क्षायाः प्रश्नस्य उपशमनं कथं भवति देवदत्तः पचति इति आकाङ्क्षा शान्तिः भवति जिज्ञासा कः पचति इति जिज्ञासा अथवा आकाङ्क्षा प्रश्नः तस्य उत्तरं देवदत्तः पचति प्रश्नस्य उपशमनम् आकाङ्क्षायाः उपशमनं जातम् इति वाक्येन उत्तरेण भवति तदेव उक्तं कः पचति कः पाकक्रियां निर्वर्तयति इति उत्थितायाः आकाङ्क्षायाः उपशमनं केन भवति देवदत्तः पचति देवदत्तः पाकक्रियां निर्वर्तयति इति वाक्येन उत्तरेण भवति देवदत्तस्य कर्तुः पाकक्रियायां तत्र किं भवति देवदत्तस्य कर्तुः पाकक्रियया सह सम्बन्धः यदि न अभविष्यत् तर्हि आकाङ्क्षायाः उपशमनमपि न अभविष्यत् अर्थः स्पष्टः यदि देवदत्तशब्दस्य पचति इति क्रियापदेन सह यदि सम्बन्धः न भवति अन्वयः न भवति तर्हि आकाङ्क्षा शान्ता न भवति आकाङ्क्षा तिष्ठति तस्मात् किं भवति अत्र जातं च उपशमनम् आकाङ्क्षायाः उपशमनं जातं कः का आकाङ्क्षा कः पचति उत्तरं देवदत्तः पचति भवताम् आकाङ्क्षा शान्ता प्रथमा आकाङ्क्षा शान्ता एव कः पचति इति आकाङ्क्षा आसीत् उत्तरम् अभवत् देवदत्तः पचति तत्र आकाङ्क्षा शान्ता अतः क्रियया सह सम्बन्धः अस्ति इति ज्ञायते यदि क्रियया सह सम्बन्धः नास्ति चेत् यदा उदाहरणं वदामि कः पचति इति प्रश्नः कः पचति इति प्रश्नः उत्तरमुक्तं ग्रामस्य इति केनापि उत्तरमुक्तं ग्रामस्य पचति तर्हि भवताम् आकाङ्क्षा शान्ता भवति वा भवतः आकाङ्क्षा किमासीत् कः पचति अहम् उत्तरम् उक्तवान् ग्रामस्य पचति भवन्तः किं वदेयुः महोदय अस्माकम् आकाङ्क्षा शान्ता न अस्माकम् आकाङ्क्षायाः उपशमनं जातं न तर्हि स्पष्टं तत्र किं नास्ति क्रियया सह सस्य सम्बन्धः नास्ति देवदत्तः इत्युच्यते क्रियया सह सम्बन्धः जातः एवम् अन्यकारकादौ अपि ज्ञेयम् इति एकं सामान्यं विवरणम् अर्थात् पूर्वोक्त क्रियान्वयी कारकम् इत्यस्य विवरणं दत्तवान् अत्र आचार्यः तत्र एतेन क्रियया सह सम्बन्धः यदा भवति क्रियया सह सम्बन्धः भवति नामरूपस्य तत्र क्रिया सह सम्बन्धः अस्ति तेन सह आकाङ्क्षा शान्तिरपि भवति इत्यर्थः अग्रे एतद् इदानीम् अत्र समाप्तम् एतद् वस्तुतः गतसप्ताहस्य कृते सिद्धं कृतमासीत् परन्तु गतसप्ताहे सः विषयः इदानीं किञ्चित् विषयान्तरं गच्छामः किञ्चित् इतोपि किञ्चित् अन्तः गच्छामः वयं विषयस्य यदा वयं जानीमः यदा वयं एकं क्रियापदं स्वीकुर्मः एकं क्रियापदं वयं स्वीकुर्मः चेत् तत्र किमस्ति एकम् उदाहरणाय तत्र पश्यतु
यदा एकं क्रियापदं स्वीकृतवन्तः पचति इति क्रियापदमस्ति। पचति इति क्रियापदमस्ति चेत् वयं जानीमः, तत्र वयं पृच्छामः चेत् तत्र भागद्वयं भवति। भागद्वयमस्ति। पचति इति क्रियापदं, तत्र भागद्वयमस्ति। किं किमस्ति इति पश्यामः। पच इति अस्ति। पच इत्युक्ते किं भवति तद्? पच इत्युक्ते पच नाम धातुः इति वयं वदामः। रूट्, एक रूट् भवति। एक क्रियापदस्य वयं किञ्चित् अनालिसिस् कुर्मः, विश्लेषणं कुर्मः। पच इति धातुः भवति। तदनन्तरं कः भागः द्वितीयः अस्ति? ति इति द्वितीयः भागः भवति। ति इति द्वितीयः भागः भवति। ति इति किं भवति? ति इति प्रत्ययः भवति। ति इति प्रत्ययः। तर्हि भागद्वयम् एकवारं वयं एतद् अत्यन्तं महत्त्वपूर्णविषयः। तर्हि एतस्य नाम अस्ति प्रत्ययः। प्रत्ययः। तर्हि एकं क्रियापदं पचति इति अहं क्रियापदम् उदाहरणाय स्वीकृतवान्। तर्हि पचति इति क्रियापदस्य भागद्वयं। पच धातु, ति इति प्रत्ययः इति द्वयं भवति। रैट्? एतत् स्पष्टमस्ति। अर्थात् सर्वेषु अपि क्रियापदेषु भागद्वयं। पच अथवा धातु इति एकः भागः, प्रत्ययः इति अपरः भागः। धातु अनन्तरं प्रत्ययः, एतयोः द्वयोः योजनेन क्रियापदं भवति, सिद्धं भवति, सिद्धरूपं भवति। तर्हि पच इति वयं रूट् इति वदामः। धातु इत्युक्ते रूट् वस्तुतः मुख्य बेसिक् शब्द धातु। प्रत्ययः इति सफिक्स्, तदपि वयं जानीमः। तर्हि एतयोः द्वयोः अपि भिन्न भिन्न प्रयोगः अस्ति, उपयोगः अस्ति। धातोः अर्थः भिन्नः भवति, प्रत्ययस्य अर्थः भिन्नः भवति। क्रियापदमिति अत्यन्तं सङ्कीर्णं, बहुविध अर्थाः अन्तर्भूताः सन्ति वस्तुतः। तद् क्रियापदानां महत्त्वं तदस्ति। तर्हि पच धातुं वयं स्वीकुर्मः। इदानीं तत्र भागद्वयं भवति। धातोः अर्थः कः? प्रत्ययस्य अर्थः कः? प्रत्ययः इत्युच्यते प्रत्ययस्य एतस्य अपर नाम अपि अस्ति। तन्नाम नाम प्रत्ययः अपि इति वयं वदामः। अन्यथा वयम् एवं कुर्मः, तत्र एवं इतः एवं निष्कासयामि अहम्, अत्रैव स्थापयामि। किं भवति? तिङ् प्रत्ययः अस्ति। प्रत्ययः भिन्न प्रत्ययाः भवन्ति अत्र। अहं किञ्चित् इतोपि स्पेशलैस् कृत्वा वदामि। कः प्रत्ययः अस्ति? तिङ् प्रत्ययः अस्ति। तिङ् प्रत्ययः अस्ति इति जानन्तु। यदा धातोः भागद्वयं, तर्हि किं किम् अस्ति? इदानीं स्पष्टमभवत्। पच धातुः, तेति तिङ् प्रत्ययः जातः। रैट्? तर्हि तत्र तिङ् प्रत्ययः च। तर्हि पच धातोः अपि कश्चन अर्थः भवति, तिङ् इति प्रत्ययस्य अपि कश्चन अर्थः भवति। तद् अस्माभिः अन्वेष्टव्यं, वस्तुतः पठितव्यं भवति। धातोः अर्थाः के? एकधातोः उच्चारणकाले तस्मात् किं कस्य अर्थस्य बोधः भवति? ति इति द्वितीयः विषयः, तिङ् प्रत्ययः। तस्य उच्चारणेन कस्य अर्थस्य बोधः भवति इति अस्माभिः चिन्तनीयमस्ति। तस्मादेव इदानीम् अग्रिमः विषयः अत्र आरब्धः। तत्र प्रथममस्ति धात्वर्थः इति विषयः। धात्वर्थः कः? धात्वर्थः कः इति प्रश्नः। तर्हि तस्य एवम् उत्तरं पश्यतु। धातुः नाम, धातोः अर्थः नाम एकं तु फलम्, अपरं तु व्यापारः इति अर्थद्वयमस्ति। धातोः अर्थद्वयं किं किं? फलम् अनन्तरं व्यापारः च। फलमपि धातोः अर्थः अस्ति, व्यापारोऽपि धातोः अर्थः अस्ति। तर्हि तत्र इदानीं तस्य विश्लेषणं कृत्वा पश्यामः। तत्र वयं पश्यामः, इदानीं किञ्चित् विश्लेषणं कुर्मः पचति इत्यस्य। पचति इत्यादौ तिङन्ते प्रकृतिः पच धातुः, एतद् वयम् अत्र दृष्टवन्तः। पश्यतु, पचति इत्यत्र पच धातुः, अनन्तरं तत्र द्वितीयः विषयः अस्ति
प्रकृतिः पच धातुः प्रत्ययश्च तिङ् तिङ् प्रत्ययः भवति। इदानीं पश्यतु एवमेवं पक्ववान् पचन् इत्यादौ कृतन्तेऽपि प्रकृतिः प्रत्ययश्च भवति। यदा उदाहरणाय तत्र वयं पश्यामः। इदानीम् एकम् उदाहरणं वयं स्वीकुर्मः। पक्ववान् इति अस्ति। पक्ववान् इति भवतु। तर्हि तत्र किं किं भवति? पक्ववान् इत्यत्र किं किं भवति? अत्र धातु अस्ति, पच धातु अस्ति एव। तदनन्तरं पुनः तत्र तिङ् प्रत्ययः न भवति। तत्र कः प्रत्ययः भवति? अग्रे कृत् प्रत्ययः भवति। कृत् प्रत्ययः कीदृशः कृत् प्रत्ययः भवति? तवत् तवतु प्रत्ययः भवति। पश्यतु, पक्ववान् इत्यत्र तवतु प्रत्ययः भवति। तत्र अपरं तत्र उदाहरणं दत्तं किमासीत्? पचन् इति आसीत्। पचन् प्रत्ययात् पच अनन्तरं कृत् भवति, पच अनन्तरं कृत् प्रत्ययः भवति। तर्हि तत्र किं भवति? कृत् प्रत्ययः भवति पच। कृत् प्रत्ययः तस्मात् भवता उक्तं सत्यं। किं भवति? कः प्रत्ययः भवति? शत्रुप्रत्ययः भवति। शत्रुप्रत्ययः भवति। पश्यतु, एतदेव तत्र दत्तमस्ति। अत्र वयं पश्यामः, तत्रापि प्रकृतिः कृतन्तेऽपि प्रकृतिः प्रत्ययश्च भवतः। तत्रापि प्रकृतिः धातुः, तत्र भेदः नास्ति। प्रत्ययश्च कृत् भवति। अत्र भेदः, अत्र तिङ् प्रत्ययः आसीत्, अनन्तरम् अत्र तु किं भवति? कृत् प्रत्ययः भवति। धातोः प्रत्ययद्वयमेव भवति। एकं तु तिङ् प्रत्ययः भवति, अपरं तु कृत् प्रत्ययः भवति। एतद् विहाय अन्य प्रत्ययः धातोः न भवति। एवं च धातोः द्वे प्रत्ययाः, द्वे इति मुद्रितं, तत्र मुद्रणदोषः। धातोः तत्र क्षम्यतां, धातोः द्वये प्रत्ययाः भवन्ति। किं किं भवन्ति? तिङः अनन्तरं कृतश्चेति तत्र धातोः अर्थः निरूप्यते। तत्र एवमस्ति। इदानीं क्लियर् अस्ति? धातोः प्रत्ययद्वयम्, एकं तु किं भवति? कस्मिन् अर्थे भवति? एकं तु तिङ् प्रत्ययः भवति, अपरं तु कृत् प्रत्ययः भवति। इति प्रत्ययद्वयं धातोः भवति। धातोः इति अधिकारः भवति। अहं दर्शयामि, एतदपि दर्शयामि एकक्षणं। तत्र एतत् पश्यतु, एतदेक अधिकारसूत्रमपि अस्ति। पश्यतु, अत्र तृतीयाध्यायस्य प्रथमपादस्य इदं सूत्रं, तत्र कश्चन अधिकारसूत्रमस्ति धातोः इति। पश्यतु, अत्र धातोः इत्युक्ते एतत् सूत्रात् आरभ्य तृतीयाध्यायस्य समाप्तिपर्यन्तं ये प्रत्ययाः भवन्ति ते धातोः भवेयुः इति। तत् तिङ् प्रत्ययः अनन्तरं कृत् प्रत्ययः भवति। अर्थात् अष्टाध्याय्याः तृतीयाध्याये एतस्य विवरणमस्ति। अष्टाध्यायी इति ग्रन्थस्य तृतीयाध्याये एतद् विवरणमस्ति धातोः इति। तदुक्त्वा अग्रे गच्छामः। तर्हि एतदपि अभवत्। एतत् समाप्तम्। अग्रे तथा हि, इदानीम् एतस्य विवरणं पश्यामः। तथा हि धातुः फलं व्यापारं च बोधयति इति उक्तम्। धातुः फलं व्यापारं च बोधयति। तत्र पश्यामः। तत्र पचति इत्यत्र पच धातुः अस्ति। सः पच धातुः विक्लित्तिरूपं फलं, विक्लित्ति इति एकं टेक्निकल् टर्म् अस्ति। विक्लित्ति नाम यदा वयं तण्डुलं स्थापयामः, तण्डुलं पाकाय स्थापयामः, तर्हि पाकानन्तरं तण्डुलं मृदु भवति खलु, ओदनं भवति। तस्य परिणामः विक्लित्ति इति उच्यते। विक्लित्ति इति उच्यते। पूर्वं तद् किमासीत्? कठिनमासीत् तण्डुलरूपेण। तदनन्तरं यदा वयं तत्र पाकं कुर्मः तर्हि तस्य किं भवति? मृदु विशदत्वं भवति। अर्थात् तद् मृदु अपि भवति, बृहदाकारः अपि भवति। यदा वयं तद् सामान्यविषयः, सर्वे जानन्ति। तत्र यदा तण्डुलं पाकं कुर्मः चेत्
साफ्ट् भवति, बृहदाकारमपि प्राप्नोति। तेन वयम् एक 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 किञ्चित् अल्पं तण्डुलं स्थापयति चेदपि ओदनं भवति चेत् अधिकं दृश्यते। तस्य कारणं किमस्ति? मृदुविषदत्वमिति। तस्य नाम अस्ति विक्लिति। यदा विक्लिति इति भवति, तस्य संस्कृते विक्लिति इति भवति। तर्हि पच धातोः फलं नाम किमस्ति? विक्लितिरूपं फलं। पचति, तण्डुलं पचति। तण्डुलं पचति इत्युक्ते विक्लितिरूपं फलं प्राप्नोति इत्यर्थः। तण्डुलादौ जायमानः विकारः इति यावत्। तस्य आशयः कः? तण्डुलादौ तण्डुलं वा यत्किमपि वा पाकं कर्तुं भवन्तः स्थापयन्ति, तत्र यः विकारः उत्पद्यते सः विकारः फलं। सः विकारः फलं तस्य। तदनुकूलं च व्यापारं च बोधयति। तर्हि फलमपि भवति, फलस्य कृते यः व्यापारः आवश्यकः सः व्यापारः अपि भवति। उभयमपि पच धातु बोधयति। अर्थात् पचति इत्युक्ते तत्र कश्चन व्यापारः अपि अस्ति, पचति इत्युक्ते तत्र किञ्चन फलमपि अस्ति। तर्हि धातोः अर्थद्वयं किं किम् अस्ति? फलम् अनन्तरं व्यापारः। एतद् अत्यन्तं महत्त्वपूर्णम्। एतस्य आधारेणैव तत्र सकर्मकक्रिया, अकर्मकक्रिया, कर्तरिप्रयोगः, कर्मणि प्रयोगः इत्यादि सर्वमपि एतस्य उपरि आधारितमस्ति। पश्यतु, इदानीं वाक्यम्, इदानीं तत्र अर्थः स्पष्टः। धातुः तिङ् प्रत्ययः मिलित्वा क्रियापदं भवति। धातोः अर्थः फलं, व्यापारः च। उदाहरणाय पचति इति क्रियापदं स्वीकृतवन्तः। पचति इत्यत्र पच इति धातु, ति इति वर्तमानकालप्रत्ययः। पच इति धातोः अर्थद्वयं फलं, व्यापारः च। फलं नाम किं भवति? विक्लितिरूपं फलं। विक्लिति नाम किमस्ति? मृदुविषदत्वं। तण्डुलादौ जायमानः विकारः इति यावत्। पुनः द्वितीयः विषयः व्यापारः। तर्हि विक्लितिरूपं फलं प्राप्तुं कश्चन व्यापारः आवश्यकः, आक्षन्। व्यापारः नाम आक्षन्। किमपि तत्र व्यापारः आवश्यकः। तर्हि तदनुकूलव्यापारः तं बोधयति। एवं च पच धातोः अर्थः किं भवति? विक्लित्यनुकूलव्यापारः। फलं किमस्ति? विक्लिति। व्यापारं नाम किमस्ति? तदनुकूलव्यापारः। तदनुकूलव्यापारः नाम विक्लित्यनुकूलव्यापारः। एवं शास्त्रीयपद्धत्या धात्वर्थस्य विवरणं करोति। यदा पच धातोः अर्थः नाम किं? विक्लित्यनुकूलव्यापारः इत्यर्थः। एवं एतस्य आधारेण वयं किञ्चित् अन्य शब्दानामपि वयं पश्यामः। यदा पश्यतु, गच्छति इति क्रियापदं। गच्छति इति क्रियापदं। गच्छति इति क्रियापदे किं भवति? गच्छति इति क्रियापदे वयम् एकवारं पश्यामः। भवन्तः तस्य विश्लेषणं कुर्वन्तु। गम धातु। तत्र गम धातु भवति न? गम धातु भवति। एकक्षणं। गच्छति इति क्रियापदं। तर्हि तत्र गम इति धातु भवति। गम धातु, गम इति धातु भवति, ति प्रत्ययः भवति। राइट? गम धातु ति प्रत्ययः। तर्हि धातोः अर्थः किं किम् अस्ति? फलं, व्यापारं च इति अस्ति खलु? फलं, व्यापारं च इति अस्ति। तर्हि फलं, व्यापारं च अस्ति चेत् अस्माभिः इदानीम् अत्र द्रष्टव्यं भवति। एकक्षणं। गच्छति, अत्र गम धातुः, तस्य फलमस्ति। एकः एकस्मात् प्रदेशात् अपरं प्रदेशं प्रति गच्छति। तर्हि गच्छति इत्युक्ते किं भवति? सः अपरत्र संयोगं प्राप्नोति। एकतः वियोगः भवति, अपरत्र सम्बन्धः भवति, संयोगः भवति। तर्हि तत्र व्यापारः फलं नाम संयोगरूपं फलं। संयोगरूपं फलं। गमधातोः प्रथमं फलं, संयोगरूपं फलं। तदनुकूलव्यापारं च। राइट? फलं किमस्ति? संयोगः। व्यापारः तत्र तदनुकूलव्यापारः।
तर्हि गमधातोः अर्थः किं भवति? संयोगानुकूलव्यापारः इति भवति। किं भवति? संयोग अनुकूलव्यापारः गमधातोः अर्थः। अनन्तरं पुनः किमस्ति अग्रे पश्यामः। वर्धते इति क्रियापदं। वर्धते इति क्रियापदं। वर्धते इति क्रियापदे किमस्ति? वृद्ध धातु अस्ति। तस्य फलं किमस्ति? वर्धनं। वृद्धधातोः फलं नाम किमस्ति? वर्धनं। तर्हि वर्धनरूपं फलं तदनुकूलं व्यापारं च बोधयति। सो वृद्धधातोः अर्थः किं भवति? वर्धनानुकूलव्यापारः। वर्धनानुकूलव्यापारः। एवं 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 सर्वेषामपि यदा यच्छति यच्छति ददाति इति स्वीकरोतु। ददाति इति वयं स्वीकुर्मः। ददाति इत्युक्ते तत्र किं भवति? दानं करोति। यदा अपरस्मै ददाति दानानुकूलव्यापारः। एवम् एकैकस्य शब्दस्यापि एवमेवं तत्र व्यापारः भवति। फलं च एकैकस्यापि धातोः फलमपि भवति, व्यापारः अपि भवति इति अत्र धातोः अर्थविवरणं समाप्तम् इति अर्थम्। एवं भवतः एकैकं पदमपि एकैकक्रियापदमपि स्वीकृत्य तत्र प्रकृति अनन्तरं प्रत्ययः, प्रकृतेः अर्थद्वयं फलं व्यापारः, एवम् अस्माभिः विश्लेषणं कर्तुं शक्यते। तस्य आधारेण अग्रे एतस्य प्रयोजनं किं? तद् वयम् एतद् बेसिक् स्टेप् अस्ति, प्राथमिकं ज्ञानम् एतत्। एतस्य उपरि कारकस्य अग्रिमविषयाः आधारिताः सन्ति। अन्यथा भवतः एवं न चिन्तयन्तु, अरे भवान् कारकं पाठयितुम् आरब्धवान्, अन्ततो गत्वा अत्र आगत्य भवान् क्रियापदस्य पाठनं कारयन् अस्ति इति तथा न चिन्तनीयं। कारकं पाठयितुं बेसिक् नियमाः, कारणं कारकस्य महत्त्वं नाम क्रियापदेन सह सम्बन्धः। कारकं नाम क्रियान्वयी। तर्हि क्रियाविषये सम्पूर्णज्ञानं नास्ति चेत् कारकस्य सम्बन्धं वयम् अवगन्तुं न शक्नुमः इति कृत्वा धात्वर्थं विवृतवान्। इदानीं तिङर्थम् अहम् अग्रिमे सप्ताहे तस्य विवरणं करिष्यामि। इदानीमपि किञ्चित् निमिषद्वयं निमिषत्रयमस्ति। भवन्तः यदि किमपि प्रष्टुम् इच्छन्ति प्रष्टुं शक्नुवन्ति। महोदय, एकः प्रश्नः, केन इति स्थाने कथम् इति प्रष्टुं शक्नुमः वा उभयोः इंटरचेंजेबली? आम्, शक्यते। किञ्चिदिव शक्यते, सर्वत्र न शक्यते, कुत्रचित् शक्यते। यदा भवान् अहम् इदानीम् अमेरिका राष्ट्रम् आगच्छामि, तर्हि कथम् आगच्छति इति प्रश्नः केन इति अर्थे भवति। विमानेन आगच्छामि इति कथम् इत्यस्य भवति, परन्तु केन इति केन भवति, कथम् इति कथं भवति। कारणं भवान् कथम् अस्ति इति प्रश्नः, तस्य उत्तरं केन इति न भवति, तस्य उत्तरं भिन्नमस्ति। भवान् कथमस्ति इति, तत्र कथमिति वस्तुतः तत्र अधिकं योग्यं भवति। कुत्र अहं सुखी अस्मि, अहं स्वस्थः अस्मि, एतत् सर्वं कथम् इत्यस्य उत्तरम् अपेक्षितमस्ति। केन इति भिन्नं, परन्तु शक्यते। भवान् अरे अद्य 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 महती वृष्टिः अस्ति, तर्हि भवान् कथं गच्छति? अहं कार्यानेन गच्छामि। उत्तरम् अभवत्। तत्र किञ्चित् करणार्थे कथम् इत्यस्य शेड् अस्ति, नास्ति इति न। धन्यवादः। एकः प्रश्नः, विना तृतीया विभक्त्या सह वा द्वितीया विभक्त्या सह? तत्र बहु विना इति अहं पाठयामि, चिन्ता न करणीया। द्वितीया विभक्त्या सह अपि भवति, तृतीया विभक्त्या सह अपि भवति, षष्ठी विभक्त्या सह अपि भवति। विना इति चतुर्भिः विभक्तिभिः सह अन्वयति। उपपदविभक्ति समानार्थः समानार्थे। जलेन विना मत्स्यं जीवितुं न शक्नोति, जलं विना अपि न शक्यते, जलस्य विना न शक्यते। सर्वं प्रयोगः समानमेव भवति, शक्यते। ते सर्वे विषयाः भवन्ति अग्रे। भवतां जिज्ञासा उत्तमा अस्ति, अर्थात् भवन्तः एन्जाय् कुर्वन्ति इति अहम् अवगच्छामि। वस्तुतः एतत् कारकमिति एकः प्रपञ्चः एव भिन्नः। अत्र शिक्षकस्य किञ्चित् अधिकं वक्तुम् अवसरः अस्ति।
अस्तु, अन्यः अत्र कोऽपि प्रश्नः अस्ति? वयं शेषे षष्टि इति श्रुतवन्तः, तस्मिन् विषये अग्रे पठामः वा? 100%। अस्तु। 100%। शेषे षष्टि इति अहं पाठयामि, परन्तु किञ्चित् कालः अपेक्षितः भवति। मासद्वयं भवेत्, कदाचित् एकमासः तु भवेत्, कारणम् अन्ये उक्त्वा गन्तव्यं भवति खलु मया। अन्यकारकाणां विवरणं कृत्वा अनन्तरं पुनः षष्ठीविभक्तिं स्वीकरोमि। समयः नमस्ते भवति। महोदय, एकं प्रश्नमस्ति। तत्र गतवर्गे भवान् उक्तवान् पितरौ इति पदस्य माता पितरौ इति भवितुम् अर्हति, पितरद्वयमपि भवितुम् अर्हति, किन्तु पितरौ इति जनाः उपयोगं कुर्वन्ति चेत् उभयोः मध्ये कथं वक्तुं शक्नुमः? माता इत्येव भवति। कालिदासस्य श्लोकः अस्ति खलु, जगतः पितरौ वन्दे। न तत् जानामि, मम प्रश्नः भिन्नम् अस्ति। यदा पितरौ इति कोऽपि वदन्ति तदा पितरद्वयम् इति स्वीकरणीयं वा अथवा माता पितरौ इति स्वीकरणीयं वा अथवा? स्वीकरणीयमस्ति। अस्तु अस्तु, धन्योऽस्मि महोदय। पुनः पश्यतु, एकमस्ति सन्दर्भानुसारं प्रकरणम् इति अस्ति। भवन्तः वदन्तु माम्, एकः प्रश्नः, एकनिमेषः। मम प्रकरणम् इति अत्यन्तं महत्त्वपूर्णं। अत्र अर्थबोधनाय भिन्न भिन्न उपायाः सन्ति। अयं विषयः साहित्यविषयः। तथापि अहं वदामि, यदा रामार्जुनयोः युद्धं सम्यक् प्रवृत्तं, रामार्जुनयोः युद्धं भवति वा? रामार्जुनयोः युद्धं प्रवृत्तम् इति अहम् उक्तवान्। अर्थदृष्ट्या एतद् वाक्यं शुद्धं वा न वा? बलरामः स्यात्, पुत्र अर्जुनेन सह युद्धं कृतवान्। अर्जुनेन सह रामार्जुनयोः युद्धं प्रवृत्तम् इति एतादृशवाक्यानि भवन्ति। एतद् वाक्यम् अशुद्धं नास्ति। एतत् सर्वं प्रकरणं, सन्दर्भम्, एतत् सर्वं दृष्ट्वा अर्थबोधः करणीयः। कार्तवीरार्जुनः इति अर्जुनः अस्ति, परशुरामः इति अस्ति। तर्हि रामार्जुनयोः युद्धं प्रवृत्तम् इति तत्र दशरथपुत्रः रामः नास्ति, तत्र अर्जुनः अपि कुन्तीपुत्रः अर्जुनः अपि नास्ति, तत्र परशुरामः कार्तवीरार्जुनः। एतत् सन्दर्भेण अर्थं। यदा पितरौ इति एवं भवति, पितरौ इति द्वौ पुरुषौ भवतः, एतौ पितरौ इति वदतः चेत् माता पितरौ इति अर्थः न भवति। तौ द्वौ अपि पितरौ इत्यर्थः। यदा माता अनन्तरं एक पति, एक पुरुषः, एक महिला तिष्ठति, एतौ मम पितरौ इति वदन्ति चेत् माता पितरौ इत्यर्थः। तर्हि एतत् सर्वं सन्दर्भवशात् अर्थबोधः भवति। वयं पर्टिक्युलर् एवम् इति वक्तुं न शक्नुमः। कुत्रचित् अर्थं, प्रकरणं, लिङ्गं, शब्दस्य अन्यस्य सन्निधिः इति सर्वं संयोगो विप्रयोगस्य साहचर्यं विरोधिता। अर्थं, प्रकरणं, लिङ्गं, शब्दस्य अन्यस्य सन्निधिः इति भिन्न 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 क्लोसेस् भवन्ति तत्र अर्थावगमनाय। अर्थनियामकनियमाः इति वदन्ति। अर्थानां नियामकत्वम्, अर्थात् बहवः अर्थाः भवन्ति, तत्र एकः अर्थः स्वीकरणीयः। अहं हरिं वन्दे इति वदति, अहं हरिं वन्दे इति उक्तवान्। हरिः इति शब्दस्य वानरः इत्यपि अर्थः अस्ति। हरिः इति शब्दस्य वानरः इत्यपि अर्थः अस्ति। तर्हि अहं प्रातःकाले भवन्तं वदामि अहं हरिं वन्दे। अरे महोदय, भवान् प्रातःकाले किमर्थं वानरस्य वन्दनं करोति इति कोऽपि न पृच्छति। तत्र सन्दर्भानुसारं सर्वे जानन्ति हरिम् इति, तत्र भगवतः विष्णुः वन्दनं करोति इति भवति। तर्हि एतत् सर्वम् अयं विषयः अलङ्कारिकः विषयः, किञ्चित् अर्थबोध, परन्तु एतत् सर्वं वैयाकरणानां कार्यम्, एतत् सर्वं वक्तव्यम् इति। एनिवे इति मम इदानीं पर्याप्तम् इति मन्ये, बहु अभवत्। तर्हि कारकं भवन्तः अवगन्तुं शक्नुवन्ति खलु? कुत्रचित् समस्या अस्ति चेत् चिन्ता नास्ति। वस्तुतः बहु आनन्दविषयः एषः। अग्रिमविषये अग्रिम यदि कस्यापि संशयः नास्ति चेत् वयम् इदानीम् अत्र तिष्ठामः। अग्रिमवर्षे पुनः अग्रिमे सप्ताहे वयं तिङ्गर्थं स्वीकृत्य वयं चर्चां कुर्मः। अस्तु, मङ्गलश्लोकं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः,
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।